श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री पादुका सहस्रम संचार पद्धतिः एकादशी। शरदुपराम काले सन्त्यजन् योग निद्रा शरणमुपगतानां त्राणहेतो प्रयास्यन् जलदि दुहितुरङ्गान् मन्दमादाय देवी त्वयि खलु निददाति स्वं पदं रङ्गनाथः। स्पृशसि पदसरोजं पादुके निर्विघातं प्रविशसि च समस्तां देवि शुद्धान्तकक्ष्याम्। अपरमपि मुरारे पूर्वमावीरकन्यासु अभिसरणविधीनाम् अग्रिमा साक्षिणी त्वं। प्रतिभवनमनन्ये पादुके त्वत्प्रभावात् विविधवपुषि देवे विभ्रमद्यूतकाले। अभिलषितसपत्नी गेहयात्राविघातं ग्लहयति रहसत्वां षोडशस्त्रीसहस्रम्। तटभुवि यमुनायाश्चन्नवृत्तौ मुकुन्दे मुहुरधिगमहेतोर्मुह्यतां यौवतानां। शमयितुमलमासीत् शङ्खचक्रादिचिह्ना प्रतिपदविचिकित्सां पादुके बद्धतिस्ते। अधिगतबहुशाखान् मञ्जुवाच शुकादीन् सरसिजनिलयाया प्रीतये सङ्ग्रहीतुम्। प्रकटितगुणजालं पादुके रङ्गबन्धोः उपनिषदडवीषु क्रीडितं त्वत्सनातम्। मुनिपरिषदि गीतं गौतमी रक्षणं ते मुहुरनुकलयन्तो मञ्जुवाच शकुन्ताः। उषसि निजकुलायात् उत्थिता दण्डकेषु स्वयमपि पदरक्षे स्वैरमां रेडयन्ती। यमनियमविशुद्धैर्यन्न पश्यन्ति चित्तैः श्रुतिषु चुलकमात्रं दृश्यते यस्य भूमा। सुलभनिखिलभावं मां सदृष्टेर्जनस्य स्वयमुपहरसि त्वं पादुके तं पुमांसं। निधिमिव निरपायं त्वाम् अनादृत्य मोहात् अहमिव मम दोषं भावयन् शुद्रमर्थम्। मयि सति करुणाया पूर्णपात्रे त्वया किं परमुपगमनीय पादुके रङ्गनाथः। कमपि कनकसिन्धो सैकते सञ्चरन्तं कलशजलधि कन्या मेदिनी दत्तहस्तम्। अनिशमनुभवेयं पादुके त्वय्यदीनं सुचरितपरिपाकं सूरिभिः सेवनीयम्। परिसरमुपयाता पादुके पश्य मातः करणविलयकेदात् कान्तिशीके विवेके। पुरुषमुपनयन्ती पुण्डरीकाक्षमग्रे पुनरुदरनिवास क्लेशविच्छेदनं नः। सा मे भूयात् सपदि भवति पादुके तापशान्त्यै। यामारूढो दिवमिव शुभै सेव्यमानो मरुद्भिः। सौदामन्या सह कमलया सत्यजा वृत्तिहेतुः। काले काले चरति करुणा वर्षुक कृष्णमेघः।
सत्याल्लोकात् सकलमहितात् स्थानतो वारगूणां शङ्के मातः समधिकगुणं सैकतं सह्यजायाः पूर्वं पूर्वं चिरपरिचितं पादुके यत्यजन्त्या नीतो नातस्तदितमितरन् नीयते न त्वयासौ अग्रे देवी त्वयि समुनसाम् अग्रिमैरन्तरङ्गैः विन्यस्तायां विनयगरिमा वर्जितात् उत्तमागात् धत्ते पादं धरमुकुलितं त्वत्प्रभावातिशङ्की देवश्रीमान् तनुजमतनो जैत्रयात्रा स्वनन्यः पौरोधन्तान् परिकलयितुं पादुके सञ्चरिष्णोः व्यक्ता विशिका वर्तनीरङ्गभर्तुः वेलातीतश्रुतिपरिमलैर्व्यक्तिमभ्येति काल्ये विन्यासैस्ते विबुधपरिशन् मौलिविन्यासदृश्यैः आसंस्कार्याद्विजपरिषदा नित्यमभ्यस्यमाना श्रेयो हेतुः शिरसि जगत स्थायिनी स्वेन भूम्नां रङ्गाधीशे स्वयमुदयिनी क्षेप्तुम् अन्तं तमिस्रं गायत्रीव त्रिचतुरपदा गण्यसे पादुके त्वं भवतीं परस्य पुरुषस्य रङ्गिनः महिमानमेव मणिपादुमन्महे कथमन्यथा स्वमहिम प्रतिष्ठितः प्रतितिष्ठति त्वयि पदात् पदं प्रभुः तिथिरष्टमी यदावतार वैभवात् प्रथमातिथिस्रजगताम् अजायत मणिपादुके तमुपनीय वीथिकासु अतिथीकरोषि तदनन्यचक्षुषाम् अपार प्रख्यातेरशरण्यशरण्यत्वयशसाम् ननु त्वं रङ्गेन्द्रोश् चरणकमलस्थायि स्यापि शरणं यया लभ्य पङ्कुप्रभृतिभिरसौ रङ्गनगर प्रतोलीपर्यन्ते निधिरणगवाचां निरवधिः तत्तद्वासगृहाङ्गनप्रणयिन श्रीरङ्गशृङ्गारिणः वालव्यादविभक्तमन्तरगतिस्त्वं मे गतिपादुके लीलापङ्कजहल्लकोत्पलगलान् माधवीकसेकोत्थिता यत्रामोदविकल्पना विवृणुते शुद्धान्तवारक्रमम् सम्भवतु पादरक्षे सत्यसुपर्णादिर्औपवाह्यगणः यात्रासुरङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति सम्भवतु पादरक्षे सत्यसुपर्णादिर्औपवाह्यगणः यात्रासुरङ्गभर्तुः प्रथमपरिस्पन्दकारणं भवति इति श्रीरङ्गनाथपादुका सहस्रे सञ्चारपद्धतिः एकादशी।